अथ श्रीसुब्रह्मण्यसहस्रनामस्तोत्रम्। ऋषय ऊचुः। सर्वशास्त्रार्थतत्त्वज्ञ सर्वलोकोपकारक वयं चातिथयः प्राप्ता आतिथेयोऽसि सुव्रत। ज्ञानदानेन संसारसागरात्तारयस्वनः। कलौ कलुषचित्ताये नराः पापरताः सदा। केन स्तोत्रेण मुच्यन्ते सर्वपातकबन्धनैः। इष्टसिद्धिकरं पुण्यं दुःखदारिद्र्यनाशनम्। सर्वरोगहरं स्तोत्रं सूतनो वक्तुमर्हसि। श्रीसूत उवाच। शृणुध्वं ऋषयः सर्वे नैमिषारण्यवासिनः। तत्त्वज्ञानतपोनिष्ठाः सर्वशास्त्रविशारदाः। स्वयंभुवा पुरा प्रोक्तं नारदाय महात्मने। तदहं सम्प्रवक्ष्यामि श्रोतुं कौतूहलं यदि। ऋषय ऊचुः। किमाह भगवान् ब्रह्मा नारदाय महात्मने। सूतपुत्र महाभाग वक्तुमर्हसि साम्प्रतम्। श्रीसूत उवाच। दिव्यसिंहासनासीनं सर्वदेवैरभिष्टुतम्। साष्टाङ्गं प्रणिपत्यैनं ब्रह्माणं भुवनेश्वरम्। नारदः परिपप्रच्छ कृताञ्जलिरुपस्थितः। नारद उवाच। लोकनाथ सुरश्रेष्ठ सर्वज्ञ करुणाकर। षण्मुखस्य परं स्तोत्रं पावनं पापनाशनम्। धातस्त्वं पुत्रवात्सल्या तद्वद प्रणताय मे। उपदिश्यतु मां देव रक्ष रक्ष कृपानिधे। ब्रह्मा उवाच। शृणु वक्ष्यामि देवर्षे स्तवराजमिमं परम्। मातृकामालिकायुक्तं ज्ञानमोक्षसुखप्रदम्। सहस्राणि च नामानि षण्मुखस्य महात्मनः। यानि नामानि दिव्यानि दुःखरोगहराणि च। तानि नामानि वक्ष्यामि कृपया त्वयि नारद। जपमात्रेण सिद्ध्यन्ति मनसा चिन्तितान्यपि। इहामुत्र परं भोगं लभते नात्र संशयः। इदं स्तोत्रं परं पुण्यं कोटियज्ञफलप्रदम्। सन्देहो नात्र कर्तव्यः शृणु मे निश्चितं वचः। ॐ अस्य श्री सुब्रह्मण्य सहस्रनाम स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः, अनुष्टुप् छन्दः, सुब्रह्मण्यो देवता, शरजन्माक्षय इति बीजम्, शक्तिधरोक्षय इति शक्तिः, कार्तिकेय इति कीलकम्, क्रौञ्चभेदीत्यर्गलम्, शिखिवाहन इति कवचम्, षण्मुख इति ध्यानम्। श्री सुब्रह्मण्य प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम्। ध्यायेत् षण्मुखमिन्दुकोटिसदृशं रत्नप्रभाशोभितम् बालार्कद्युतिषट्किरीटविलसत्केयूरहारान्वितम् कर्णालम्बितकुण्डलप्रविलसत्कण्ठस्थलाशोभितम् काञ्चीकङ्कणकिङ्किणीरवयुतं शृङ्गारसारोदयम्। ध्यायेदीप्सितसिद्धिदं शिवसुतं श्रीद्वादशाक्षं गुहं खेटं कुक्कुटमङ्कुशं च वरदं पाशं धनुश्चक्रकं वज्रं शक्तिमसिं च शूलमभयं दोर्भिर्धृतं षण्मुखम् देवं चित्रमयूरवाहनगतं चित्राम्बरालङ्कृतम्। अथ श्री सुब्रह्मण्य सहस्रनामस्तोत्रम्। अचिन्त्य शक्तिरनघस्त्वक्षोभ्यस्त्वपराजितः। अनाथवत्सलो मोघस्त्वशोकोऽप्यजरो भयः। अत्युदारो ह्यघहरस्त्वग्रगण्यो द्विजासुतः। अनन्तमहिमापारोऽनन्तसौख्यप्रदो व्ययः। अनन्तमोक्षदोऽनादिरप्रमेयोऽक्षरोऽच्युतः। अकल्मषोऽभिरामोऽग्रधुर्यश्चामितविक्रमः। अनाथनाथो ह्यमलो ह्यप्रमत्तोऽमरप्रभुः। अरिन्दमोऽखिलाधारस्त्वणिमादिगुणोऽग्रणीः। अचञ्चलोऽमरस्तुत्यो ह्यकलङ्कोऽमिताशनः। अग्निभूरनवद्याङ्गो ह्यद्भुतोऽभीष्टदायकः। अतीन्द्रियो प्रमेयात्मा ह्यदृश्यो व्यक्तलक्षणः। आपद्विनाशकस्त्वार्य आढ्य आगमसंस्तुतः। आर्तसंरक्षणस्त्वाद्य आनन्दस्त्वार्यसेवितः। आश्रितेष्टार्थवरद आनन्द्यार्थफलप्रदः। आश्चर्यरूप आनन्द आपन्नार्तिविनाशनः। इभवक्त्रानुजस्त्विष्ट इभासुरहरात्मजः। इतिहासश्रुतिस्तुत्य इन्द्रभोगफलप्रदः। इष्टापूर्तफलप्राप्तिरिष्टेष्टवरदायकः। इहामुत्रेष्टफलद इष्टदस्त्विन्द्रवन्दितः। ईडनीयस्त्वीशपुत्र ईप्सितार्थप्रदायकः। ईतिभीतिहरश्चेड्य ईषणात्रयवर्जितः। उदारकीर्तिरुद्योगी चोत्कृष्टोरुपराक्रमः। उत्कृष्टशक्तिरुत्साह उदारश्चोत्सवप्रियः। उज्जृम्भ उद्भवश्चोग्र उदग्रश्चोग्रलोचनः। उन्मत्त उग्रशमन उद्वेगघ्नोरगेश्वरः। उरुप्रभावश्चोदीर्ण उमापुत्र उदारधीः। ऊर्ध्वरेतः सुतस्तूर्ध्वगतिदस्तूर्जपालकः। ऊर्जितस्तूर्ध्वगस्तूर्ध्व ऊर्ध्वलोकैकनायकः। ऊर्जिवानूर्जितोदार ऊर्जितोर्जितशासनः। ऋषिरेव गणस्तुत्य ऋणत्रयविमोचनः। ऋजुरूपो हृजुकर ऋजुमार्गप्रदर्शनः। ऋतम्भरो हृजुप्रीत ऋषभस्वृद्धितस्त्वृतः। लुलितोद्धारको लूतभवपाशप्रभञ्जनः। येणाङ्कधर सत्पुत्र एक येनो विनाशनः। ऐश्वर्यदश्चैन्द्रभोगी चैतिह्यश्चैन्द्रवन्दितः। ओजस्वी चौषधिस्थानमोजोदश्चौदनप्रदः। औदार्यशील औमेय औग्र औन्नत्यदायकः। औदार्य औषधकर औषधञ्चौषधाकरः। अंशुमाल्यंशुमालीड्य अम्बिकातनयोन्नदः। अन्धकारिसुतोऽन्धत्वहारी चाम्बुजलोचनः। अस्तमायोऽमराधीशो ह्यस्पष्टोऽस्तोकपुण्यदः। अस्तामित्रोऽस्तरूपश्चास्खलत्सुगतिदायकः। कार्तिकेयः कामरूपः कुमारः क्रौञ्चदारणः। कामदः कारणं काम्यः कमनीयः कृपाकरः। काञ्चनाभः कान्तियुक्तः कामी कामप्रदः कविः। कीर्तिकृत्कुक्कुटधरः कूटस्थः कुवलेक्षणः। कुङ्कुमाङ्गः क्लमहरः कुशलः कुक्कुटध्वजः। कुशानुसम्भवः क्रूरः क्रूरघ्नः कलितापहृत्। कामरूपः कल्पतरुः कान्तः कामितदायकः। कल्याणकृत्क्लेशनाशः कृपालुः करुणाकरः। कलुषघ्नः क्रियाशक्तिः कठोरः कवचीकृति। कोमलाङ्गः कुशप्रीतः कुत्सितघ्नः कलाधरः। ख्यातः खेटधरः खड्गी खट्वाङ्गी खलनिग्रहः। ख्यातिप्रदः खेचरेशः ख्यातेहः खेचरस्तुतः। खरतापहरस्वस्थः खेचरः खेचराश्रयः। खण्डेन्दुमौलितनयः खेलः खेचरपालकः। खस्थलः खण्डितार्कश्च खेचरीजनपूजितः। गाङ्गेयो गिरिजापुत्रो गणनाथानुजो गुहः। गोप्ता गीर्वाणसंसेव्यो गुणातीतो गुहाश्रयः। गतिप्रदो गुणनिधिर्गम्भीरो गिरिजात्मजः। गूढरूपो गदहरो गुणाधीशो गुणाग्रणीः। गोधरो गहनो गुप्तो गर्वघ्नो गुणवर्धनः। गुह्यो गुणज्ञो गीतिज्ञो गतातङ्को गुणाश्रयः। गद्यपद्यप्रियो गुण्यो गोस्तुतो गगनेचरः। गणनीयचरित्रश्च गतक्लेशो गुणार्णवः। घूर्णिताक्षो घृणिनिधिर्घनगम्भीरघोषणः। घण्टानादप्रियो घोषो घोराघौघविनाशनः। घनानन्दो घर्महन्ता घृणावान् घृष्टिपातकः। घृणी घृणाकरो घोरो घोरदैत्यप्रहारकः। घटितैश्वर्यसन्दोहो घनार्थो घनसङ्क्रमः। चित्रकृच्चित्रवर्णश्च चञ्चलश्च फलद्युतिः। चिन्मयश्चित्स्वरूपश्च चिरानन्दश्चिरन्तनः। चित्रकेलिश्चित्रतरश्चिन्तनीयश्च मत्कृतिः। चोरद्धश्चतुरश्चारुश्चामीकरविभूषणः। चन्द्रार्ककोटिसदृशश्चन्द्रमौलितनूभवः। छादिताङ्गश्छद्महन्ता छेदिताखिलपातकः। छेदीकृततमः क्लेशश्छत्रीकृतमहायशाः। छादिताशेषसन्तापश्छुरितामृतसागरः। छन्नत्रैगुण्यरूपश्च छादेहश्छिन्नसंशयः। छन्दोमयश्छन्दगामी छिन्नपाशश्छविच्छदः। जगद्धितो जगत्पूज्यो जगज्ज्येष्ठो जगन्मयः। जनको जाह्नवीसूनुर्जितामित्रो जगद्गुरुः। जयी जितेन्द्रियो जैत्रो जरामरणवर्जितः। ज्योतिर्मयो जगन्नाथो जगज्जीवो जनाश्रयः। जगत्सेव्यो जगत्कर्ता जगत्साक्षी जगत्प्रियः। जम्भारिवन्द्यो जयदो जगञ्जनमनोहरः। जगदानन्दजनको जनजाड्यापहारकः। जपाकुसुमसङ्काशो जनलोचनशोभनः। जनेश्वरो जितक्रोधो जनजन्मनिबर्हणः। जयदो जन्तुतापघ्नो जितदैत्यमहाव्रजः। जितमायो जितक्रोधो जितसङ्गो जनप्रियः। झञ्झानिलमहावेगो झरिताशेषपातकः। झर्झरीकृतदैत्यौघो झल्लरीवाद्यसम्प्रियः। ज्ञानमूर्तिर्ज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः। टङ्कारनृत्तविभवष्टङ्कवज्रध्वजाङ्कितः। टङ्किताखिललोकश्च टङ्कितैनस्तमो रविः। डम्बरप्रभवो डम्भो डम्बो डमरुकप्रियः। डमरोत्कटसन्नादो डिम्भरूपस्वरूपकः। ढक्कानादप्रीतिकरो ढालितासुरसङ्कुलः। ढौकितामरसन्दोहो ढुण्ढिविघ्नेश्वरानुजः। तत्त्वज्ञस्तत्त्वगस्तीव्रस्तपोरूपस्तपोमयः। त्रयीमयस्त्रिकालज्ञस्त्रिमूर्तिस्त्रिगुणात्मकः। त्रिदशेशस्तारकारिस्तापघ्नस्तापसप्रियः। तुष्टिदस्तुष्टिकृत्तीक्ष्णस्तपोरूपस्त्रिकालवित्। स्तोतास्तव्यस्तव प्रीतस्तुतिस्तोत्रं स्तुतिप्रियः। स्थितस्थायी स्थापकश्च स्थूलसूक्ष्मप्रदर्शकः। स्थविष्ठस्थविरस्थूलस्थानदस्थैर्यदस्थिरः। दान्तो दयापरो दाता दुरितघ्नो दुरासदः। दर्शनीयो दयासारो देवदेवो दयानिधिः। दुराधर्षो दुर्विगाह्यो दक्षो दर्पणशोकितः। दुर्धरो दानशीलश्च द्वादशाक्षो द्विषड्भुजः। द्विषट्कर्णो द्विषड्बाहुर्दीनसन्तापनाशनः। दन्दशूकेश्वरो देवो दिव्यो दिव्याकृतिर्दमः। दीर्घवृत्तो दीर्घबाहुर्दीर्घदृष्टिर्दिवस्पतिः। दण्डो दमयिता दर्पो देवसिंहो दृढव्रतः। दुर्लभो दुर्गमो दीप्तो दुष्प्रेक्ष्यो दिव्यमण्डनः। दुरोदरघ्नो दुःखघ्नो दुरारिघ्नो दिशाम्पतिः। दुर्जयो देवसेनेशो दुर्ज्ञेयो दुरतिक्रमः। दम्भो दृप्तश्च। देवश्च देवर्षिर्दैवज्ञो दैवचिन्तकः। धुरन्धरो धर्मपरो धनदो धृतिवर्धनः। धर्मेशो धर्मशास्त्रज्ञो धन्वी धर्मपरायणः। धनाध्यक्षो धनपतिर्धृतिमान् धूतकिल्बिषः। धर्महेतुर्धर्मशूरो धर्मकृद्धर्मविध्रुवः। धाता धीमान् धर्मचारी धन्यो धुर्यो धृतव्रतः। नित्योत्सवो नित्यतृप्तो निर्लेपो निश्चलात्मकः। निरवद्यो निराधारो निष्कलङ्को निरञ्जनः। निर्ममो निरहङ्कारो निर्मोहो निरुपद्रवः। नित्यानन्दो निरातङ्को निष्प्रपञ्चो निरामयः। निरवद्यो निरीहश्च निर्दर्शो निर्मलात्मकः। नित्यानन्दो निर्जरेशो निस्सङ्गो निगमस्तुतः। निष्कण्टको निरालम्बो निष्प्रत्यूहो निरुद्भवः। नित्यो नियतकल्याणो निर्विकल्पो निराश्रयः। नेता निधिर्नैकरूपो निराकारो नदीसुतः। पुलिन्दकन्यारमणः पुरुजित्परमप्रियः। प्रत्यक्षमूर्तिः प्रत्यक्षः परेशः पूर्णपुण्यदः। पुण्याकरः पुण्यरूपः पुण्यः पुण्यपरायणः। पुण्योदयः परं ज्योतिः पुण्यकृत्पुण्यवर्धनः। परानन्दः परतरः पुण्यकीर्तिः पुरातनः। पः प्राणेशः पन्नगः पापनाशनः। प्रणतार्तिहरः पूर्णः पार्वतीनन्दनः प्रभुः। पूतात्मा पुरुषः प्राणः प्रभवः पुरुषोत्तमः। प्रसन्नः परमस्पष्टः परः परिवृढः परः। परमात्मा परब्रह्म परार्थः प्रियदर्शनः। पवित्रः पुष्टिदः पूर्तिः पिङ्गलः पुष्टिवर्धनः। पापहारी पाशधरः प्रमत्तासुरशिक्षकः। पावनः पावकः पूज्यः पूर्णानन्दः परात्परः। पुष्कलः प्रवरः पूर्वः पितृभक्तः पुरोगमः। प्राणदः प्राणिजनकः प्रतिष्ठः पावकोद्भवः। परब्रह्मस्वरूपश्च परमैश्वर्यकारणम्। परर्धितः पुष्टिकरः प्रकाशात्मा प्रतापवान्। प्रज्ञापरः प्रकृष्टार्थः पृथुः पृथुपराक्रमः। फणीश्वरः फणिवरः फणामणिविभूषणः। फलदः फलहस्तश्च फुल्लाम्बुजविलोचनः। फडुच्चाटितपापौघः फणिलोकविभूषणः। बाहुलेयो बृहद्रूपो बलिष्ठो बलवान् बली। ब्रह्मेश विष्णुरूपश्च बुद्धो बुद्धिमतां वरः। बालरूपो ब्रह्मगर्भो ब्रह्मचारी बुधप्रियः। बहुश्रुतो बहुमतो ब्रह्मण्यो ब्राह्मणप्रियः। बलप्रमथनो ब्रह्मा बहुरूपो बहुप्रदः। बृहद्भानुतनूद्भूतो बृहत्सेनो विलेशयः। बहुबाहुर्बलः श्रीमान् बहुदैत्यविनाशकः। बिलद्वारान्तरालस्थो बृहच्छक्तिधनुर्धरः। बालार्कद्युतिमान् बालो बृहद्वक्षा बृहद्धनुः। भव्यो भोगीश्वरो भाव्यो भवनाशो भवप्रियः। भक्तिगम्यो भयहरो भावज्ञो भक्तसुप्रियः। भुक्तिमुक्तिप्रदो भोगी भगवान् भाग्यवर्धनः। भ्राजिष्णुर्भावनो भर्ता भीमो भीमपराक्रमः। भूतिदो भूतिकृद्भोक्ता भूतात्मा भुवनेश्वरः। भावको भीकरो भीष्मो भावकेष्टो भवोद्भवः। भवतापप्रशमनो भोगवान् भूतभावनः। भोज्यप्रदो भ्रान्तिनाशो भानुमान् भुवनाश्रयः। भूरिभोगप्रदो भद्रो भजनीयोऽभिषग्वरः। महासेनो महोदारो महाशक्तिर्महाद्युतिः। महाबुद्धिर्महावीर्यो महोत्साहो महाबलः। महा महाभोगी महामायी मेधावी मेखली महान्। मुनिस्तुतो महामान्यो महानन्दो महायशाः। महोर्जितो माननिधिर्मनोरथफलप्रदः। महोदयो महापुण्यो महाबलपराक्रमः। मानदो मतिदो माली मुक्ता माला विभूषणः। मनोहरो महामुख्यो महर्धिर्मूर्तिमान् मुनिः। महोत्तमो महोपायो मोक्षदो मङ्गलप्रदः। मुदाकरो मुक्तिदाता महाभोगो महोरगः। यशस्करो योगयोनिर्योगिष्ठो यमिनां वरः। यशस्वी योगपुरुषो योग्यो योगनिधिर्यमी। यतिसेव्यो योगयुक्तो योगविद्योगसिद्धिदः। यन्त्रो यन्त्री च यन्त्रज्ञो यन्त्रवान् यन्त्रवाहकः। यातनारहितो योगी योगीशो योगिनां वरः। रमणीयो रम्यरूपो रसज्ञो रसभावनः। रञ्जनो रञ्जितो रागी रुचिरो रुद्रसम्भवः। रणप्रियो रणोदारो रागद्वेषविनाशनः। रत्नार्ची रुचिरो रम्यो रूपलावण्यविग्रहः। रत्नाङ्गदधरो रत्नभूषणो रमणीयकः। रुचिकृद्रो च मानश्च रञ्जितो रोगनाशनः। राजीवाक्षो राजराजो रक्तमाल्यानुलेपनः। राजद्वेदागमस्तुत्यो रजः सत्त्वगुणान्वितः। रजनीशकलारम्यो रत्नकुण्डलमण्डितः। रत्नसन्मौलिशोभाढ्यो रणन्मञ्जीरभूषणः। लोकैकनाथो लोकेशो ललितो लोकनायकः। लोकरक्षो लोकशिक्षो लोकलोचनरञ्जितः। लोकबन्धुर्लोकधाता लोकत्रयमहाहितः। लोकचूडामणिर्लोकवन्द्यो लावण्यविग्रहः। लोकाध्यक्षस्तु लीलावान् लोकोत्तरगुणान्वितः। वरिष्ठो वरदो वैद्यो विशिष्टो विक्रमो विभुः। विबुधाग्रचरो वश्यो विकल्पपरिवर्जितः। विपाशो विगतातङ्को विचित्राङ्गो विरोचनः। विद्याधरो विशुद्धात्मा वेदाङ्गो विबुधप्रियः। वचस्करो व्यापकश्च विज्ञानी विनयान्वितः। विद्वत्तमो विरोधिघ्नो वीरो विगतरागवान्। वीतभावो विनीतात्मा वेदगर्भो वसुप्रदः। विश्वदीप्तिर्विशालाक्षो विजितात्मा विभावनः। वेदवेद्यो विधेयात्मा वीतदोषश्च वेदवित्। विश्वकर्मा वीतभयो वागीशो वासवार्चितः। वीरध्वंसो विश्वमूर्तिर्विश्वरूपो वरासनः। विशाखो विमलो वाग्मी विद्वान् वेदधरो वटुः। वीरचूडामणिर्वीरो विद्येशो विबुधाश्रयः। विजयी विनयी वेत्ता वरीयान् विरजावसुः। वीरघ्नो विज्वरो वेद्यो वेगवान् वीर्यवान् वशी। वरशीलो वरगुणो विशोको वज्रधारकः। शरजन्मा शक्तिधरः शत्रुघ्नः शिखिवाहनः। श्रीमान् शिष्टः शुचिः शुद्धः शाश्वतो श्रुतिसागरः। शरण्यः शुभदः शर्म शिष्टेष्टः शुभलक्षणः। शान्तः शूलधरः श्रेष्ठः शुद्धात्मा शङ्करः शिवः। शितिकण्ठात्मजः शूरः शान्तिदः शोकनाशनः। षाण्मातुरः षण्मुखश्च षड्गुणैश्वर्यसंयुतः। षट्चक्रस्थः षडूर्मिघ्नः षडङ्गः श्रुतिपारगः। षड्भावरहितः षट्कः षट्शास्त्रस्मृतिपारगः। षड्वर्गदाता षड्ग्रीवः षडरिघ्नः षडाश्रयः। षट्किरीटधरः श्रीमान् षडाधारश्च षट्क्रमः। षट्कोणमध्यनिलयः षण्डत्वपरिहारकः। सेनानीः सुभगस्कन्दः सुरानन्दः सदाङ्गतिः। सुब्रह्मण्यः सुराध्यक्षः सर्वज्ञः सर्वदः सुखी। सुलभः सिद्धिदः सौम्यः सिद्धेशः सिद्धिसाधनः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धसाधुः सुरेश्वरः। सुभुजः सर्वदृक्साक्षी सुप्रसादः सनातनः। सुधापतिः स्वयं ज्योतिः स्वयंभूः सर्वतोमुखः। समर्थः सत्कृतिः सूक्ष्मः सुघोषः सुखदः सुहृत्। सुप्रसन्नः सुरश्रेष्ठः सुशीलः सत्यसाधकः। सम्भाव्यः सुमनाः सेव्यः सकलागमपारगः। सुव्यक्तः सच्चिदानन्दः सुवीरः सुजनाश्रयः। सर्वलक्षणसम्पन्नः सत्यधर्मपरायणः। सर्वदेवमयः सत्यः सदा मृष्टान्नदायकः। सुधापी सुमतिः सत्यः सर्वविघ्नविनाशनः। सर्वदुःखप्रशमनः सुकुमारः सुलोचनः। सुग्रीवः सुधृतिः सारः सुराराध्यः सुविक्रमः। सुरारिघ्नः स्वर्णवर्णः सर्पराजः सदा शुचिः। सप्तार्चिर्भूः सुरवरः सर्वायुधविशारदः। हस्तिचर्माम्बरसुतो हस्तिवाहनसेवितः। हस्तचित्रायुधधरो हृताघो हसिताननः। हेमभूषो हरिद्वर्णो हृष्टिदो हृष्टिवर्धनः। हेमाद्रिभिध्वंसरूपो हुङ्कारहतकिल्बिषः। हिमाद्रिजातातनुजो हरिकेशो हिरण्मयः। हृद्यो हृष्टो हरिसखो हंसो हंसगतिर्हविः। हिरण्यवर्णो हितकृद्धर्षदो हेमभूषणः। हरप्रियो हितकरो हतपापो हरोद्भवः। क्षेमदः क्षेमकृत्क्षेम्यः क्षेत्रज्ञः क्षामवर्जितः। क्षेत्रपालः क्षमाधारः क्षेमक्षेत्रः क्षमाकरः। क्षुद्रघ्नः क्षान्तिदः क्षेमः क्षितिभूषः क्षमाश्रयः। क्षालिताघः क्षितिधरः क्षीणसंरक्षणक्षमः। क्षणभङ्गुरसन्नद्धघनशोभिकपर्दकः। क्षितिभृन्नाथतनया मुखपङ्कजभास्करः। क्षताहितः क्षरः क्षन्ता क्षतदोषः क्षमानिधिः। क्षपिताखिलसन्तापः क्षपानाथसमाननः। इति नाम्नां सहस्राणि षण्मुखस्य च नारद। यः पठेच्छृणुयाद्वापि भक्तियुक्तेन चेतसा। स सद्यो मुच्यते पापैर्मनो वाक्कायसम्भवैः। आयुर्वृद्धिकरं पुंसां स्थैर्यवीर्यविवर्धनम्। वाक्येनैकेन वक्ष्यामि वाञ्छितार्थं प्रयच्छति। तस्मात् सर्वात्मना ब्रह्मन्नियमेन जपेत् सुधीः। इति श्रीस्कान्दे महापुराणे ईश्वरप्रोक्ते ब्रह्मनारदसंवादे षण्मुखसहस्रनामस्तोत्रम् सम्पूर्णम्।